ॐ श्री गणेशाय नमः। इन्द्रकृतां श्रीलक्ष्मीस्तोत्राम्। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै शारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभि सा गवां माता दक्षिणायज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालयी स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकम् जीवनमृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बाध्वैर्बान्धवैः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स्वबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा मातास्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मात्रहीनस्नान्धस्तु स ते जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चिताम् सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुकाः सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम् प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च इत्युक्त्वा त्वमहेन्द्रस्य सर्वैः सुरगणैः सह प्रणमाम शास्त्रनेतृ। मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थी च पुनः पुनः। देवीभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो हरेः स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैव स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा सुभाषितं चौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रणाम्। सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै शारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता। सुरभि सा गवां माता दक्षिणायज्ञकामिनी। अदितिर्देव माता त्वं कमला कमलालयी। स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत्सर्वे भस्मीभूतमसारकम्। जीवनमृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बाध्वैर्बान्धवैः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः स्वबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। तथा मातास्तनान्धानां शिशूनां शैशवे सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः। मात्रहीनस्नान्धस्तु स ते जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्यैव निश्चिताम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके। वैरिग्रस्तां च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुकाः। सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम्। प्रभावां च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्त्वा त्वमहेन्द्रस्य सर्वैः सुरगणैः सह प्रणमाम सास्रुनेतृ मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थी च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो हरेः स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैव स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा सुभाषितं चौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रणाम्। सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता। सुरभि सा गवां माता दक्षिणायज्ञकामिनी। अदितिर्देव माता त्वं कमला कमलालयी। स्वाहा त्वं च हविर्दाने। कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत्सर्वे भस्मीभूतमसारकम्। जीवनृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बाध्वैर्बान्धवैः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः स्वबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। तथा मातास्तनान्धानां शिशूनां शैशवे सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः। मात्रहीनस्नान्धस्तु स ते जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चिताम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके। वैरिग्रस्तां च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुकाः। सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम्। प्रभावां च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्त्वा त्वमहेन्द्रस्य सर्वैः सुरगणैः सह। प्रणमाम सास्रुनेतृ मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थी च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो हरेः स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैव स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा सुभाषितं चौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रणाम्। सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै शारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्न पालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभि सा गवां माता दक्षिणायज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालयी स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत्सर्वे भस्मीभूतमसारकम् जीवनमृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बाध्वैर्बान्धवैः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स्वबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा मातास्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मात्रहीनस्नान्धस्तु स ते जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चिताम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुकाः सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम्। प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्त्वा त्वमहेन्द्रस्य सर्वैः सुरगणैः सह प्रणमाम सास्रुनेतृ मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुः परिहारं सुरार्थी च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो हरेः स्थानं हृष्टा शिरोदशायिनः ययुतश्चैव स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा सुभाषितं च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रणाम्। सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभि सा गवां माता दक्षिणायज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालयी स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकम् जीवनृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बाध्वैर्बान्धवैः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स्वबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा मातास्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मात्रहीनस्नान्धस्तु स ते जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चिताम् सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुकाः सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि। यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम्। प्रभावां च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्त्वा च महेन्द्रस्य सर्वैः सुरगणैः सह प्रणमाम सास्रुनेतृ मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थी च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो हरेः स्थानं हृष्टा क्षीरोदशायिनः। ययुतश्चैव स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा सुभाषितं चौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रणाम्। सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता। सुरभि सा गवां माता दक्षिणायज्ञकामिनी। अदितिर्देव माता त्वं कमला कमलालयी। स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत् सर्वे भस्मीभूतमसारकम्। जीवनृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बाध्वैर्बान्धवैः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। तथा माता स्तनान्धानां शिशूनां शैशवी सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः। मात्रहीनस्नान्धस्तु स ते जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चिताम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके। वैरिग्रस्तां च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुकाः। सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम्। प्रभावां च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्त्वा त्वमहेन्द्रस्य सर्वैः सुरगणैः सह। प्रणमाम शास्त्रनेतृ मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थी च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो हरेः स्थानं हृष्टा क्षीरोदशायिनः। ययुतश्चैव स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा सुभाषितं चौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रणाम्। सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै शारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्न पालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभि सा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालयी स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकम् जीवनृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बाध्वैर्बान्धवैः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स्वबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा मातास्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मात्रहीनस्नान्धस्तु स ते जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चिताम् सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम् प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च इत्युक्त्वा त्वमहेन्द्रस्य सर्वैः सुरगणैः सह प्रणमाम सास्रुनेतृ मूर्धाञ्चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुः परिहारं सुरार्थी च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि ययुर्देवाश सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो हरेः स्थानं हृष्टा क्षीरोदशायिनः ययुतश्चैव स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा सुभाषितं चौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रणाम् सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै शारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभि सा गवां माता दक्षिणायज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालयी स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत् सर्वे भस्मीभूतमसारकम् जीवनृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बाध्वैर्बान्धवैः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स्वबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा मातास्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मात्रहीनस्नान्धस्तु स ते जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चिताम् सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुकाः सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम् प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च इत्युक्त्वा त्वमहेन्द्रस्य सर्वैः सुरगणैः सह प्रणमाम सास्रुनेतृ मूर्धाञ्चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थी च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। ययुर्देवाश सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो हरेः स्थानं हृष्टा क्षीरोदशायिनः। ययुतश्चैव स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा सुभाषितं चौच देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्द्रणाम्। सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः।